మూక పంచసతి పాదారవిందశకం యాభై ఒకటో శ్లోకం అవిశ్రాంతం కవచ కందర ప్రౌం పటాళీం ప్రకటయన్ ప్రచండం ఖండియ మమక్షితరసో వేతండేంద్ర तव चरणकण्ठीरवपतिः पुरस्तत्कामाक्षी प्रचुरसमाखण्डलपुरी पुरन्द्रीणां लास्यं तव ललितमालोक्यशनकैः नखश्रीभिस्मैरा नका बहुवितनुतेनूपुररवै चमत्कृत्या सिङ्के शरणयुगलीचारुरचना सरोजं निन्दन्ती नखकिरणकर्पूरशिशिरा सी निषिक्ता मारारेर्मकुटशिशिरेखाहि मजलैः स्फुरन्ती कामाक्षी स्फुटरुचिमये पल्लवचये तवादत्ते मैत्रीम् अधिकसुदृशापादयुगली नतानां सम्पत्ते अनवरतमाकर्षणजपः प्ररोहः संसार प्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षी स्मरहरमनोहोहनजपः पटीयान्नपायत् पदनलिनमञ्जीरनि नदहा वितन्विधानाधे मम शिरसि कामाक्षि कृपया पदां भोजन्यासं पिबन्तो पिबन्तोयन्मुद्रां प्रकटमुपकम्पापरिसरं रुषानानद्यन्ते ముఖా ప్రణామోద్య బృందారకముకుటమందారకలికా విలోబ ప్రకరమయ ధూమ ప్రచురిమా ప్రదీప్త పాదబ్జ ద్యుతిత్యలహరీ కృశానకామాక్ష मम दह तु संसारविपिनं वळक्षस्त्रीर्वृक्षाधिपसि सुसदृक्षा तव नखै सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षिपित भव वचो वै च क्षण्यम् चरणयुगलीपक्ष्मलयतात् समन्तात्कामाक्षि क्षततिमिरसन्तानसुभगा ननन्ताभिर्भाभिर्दिनमनुदिगन्तान् विरचयन् अहन्ताया हन्ता मम जिडिमदन्तावळपुरी त्रिभिन्तां सन्तापं तव चरणचिन्तामणिरसौ दधानो भास्वत्ता अमृतनिलयो लोहि तवपो विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषिकामाक्षि भजतां तमकेतुर्माता स्तवचरणपद्यो विजयते नयन्तीं दासत्वं नळिनभवमुख्या न सुलभा प्रदानादीनाना अमरतरुदौर्भाग्यजननीं जगज्जन्मक्षेमाक्षयविदशुकामाक्षिपदयो दुरीणामिष्टेकास्तव भणितु आहोपुरुषिकां जनोयं सन्तप्तो जननि भव चण्डां सुकिरणैः अलब्धैकं सीतं कणमपि परिज्ञानपयसः मार्गे पान्दः तव झटितिकामाक्षिशिशिरां पदाम्भोजायाम् परमशिवजाये मृगयते जयत्यम्बश्रीमन्नखकिरणचीनां सुखमयं वितानां बिभ्राणे सुरमकुटसंघट्टमसृणे निजारुण्यक्षौमास्तरणवतिकामाक्षि सुलभा बुधैः तव चरणमाणिक्यभवने प्रतीमः कामाक्षि स्फुरिततरुणादीच्यकिरणां श्रियोमूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्रा मा पूरयति यदसौ द्वान्तमखिलं धुनीते दिग्भागान् अपि च महसा पाटलयते

विवेकाम्भस्रोतः स्नपनपरिपाटीशिचिरते समीभूते सहस्रस्मरणहलसङ्कर्षणवशात् सतां चेतः क्षेत्रे वपति तव कामाक्षि चरणो महसंविश्वस्य प्रकरपरबीजं गिरिसुते दधानो मन्दारस्तबकपरिपाटीं न खरु च वहन्दीप्ता सोणाङ्गुलिपटलचम्पेयकलिकाः असोखोल्लासं नः प्रचुरयति कामाक्षिचरणो विकासीवासन्ता समय इव ते सर्वदयते नखांसुप्राचुर्यप्रसृमरमराळाभिधवला स्फुरन्मञ्जीरोद्यन्मरकतमः सैवलयुतः भवत्यः कामाक्षी स्फुटचरणपाटल्यकपटो नदसोडाभीक्ष्यो नगपतितनूजे विजयते धुनानां पङ्कौघो परमसुलभं कण्टककुलै विकासव्यासङ्गं विदधदपराधीनमनिशं नखेन्दुज्योत्स्नाभिर्विशदरुचिकामाक्षि नितरा असामान्यं मन्ये सरसिजमीदं ते पदयुगम् करीन्द्राया दृह्यत्यलसगतिलीलासु विमलैः पयोजैर्माश्चर्यं प्रकटयति कामं कलयते पदं भोज द्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां सान्तानां कथमनिमस्मै स्पृहयते निरस्तासोणीं ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्यारुचिरचलराजन्यतनये असामध्यादेवं परिभवितुमेतस्समरुचां सरोजानां जाने मुकुळयति शोभां प्रतिदिनम् उपाधिक्षधाक्ष्यं तव चरणनाम गुरुरसौ मराळानां शङ्खे मसृणगतिलालित्यशरणौ अतस्ते निस्तन्द्रं नियतममुनासख्यपदवीं प्रसन्नं पाधोजं प्रतिदधति कामाक्षि कुतुकम् दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैर्द्विजाधीश्लाघाविधिषु विदधकुलतां रजो मिश्रैर्पद्मैर्नियतमपि कामाक्षिपदयो विरोधस्ते युक्तो विषमशरवैरिप्रियतमे कवित्वश्री मे श्रीकरणनिपणौ च क्षणचणौ विपन्नानां श्रीमन्नडिनमशृणौ सोणकिरणौ मुनिन्द्राणामन्तः करणशरणौ मन्दशरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ सर्वस्मादपि च परयोर्मुक्तिकरयो नखश्रीभिर्योस्ना कलिततुलयोस्त्राम्रदलयोः निलीयेकामाक्ष्या निगमनुतयोर्नाकिनतयो निरस्तप्रोन्मीला नळिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिम्ना सोणिं न भगवति दधाते सदृशतां वने पूर्वस्वेच्छा सततमवने किन्तु जगतां परस्येत्तं भेधा पुरतिहृदि कामाक्षि सुधियाम् कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदये सदैवानान्द्राद्रान् विरचयति वाचं यमजनान् प्रकृत्या ते सोणाचः अपि च कामाक्षिचरण मनीषानैर्मल्यं कथमिव नृणां मं सलयते चलतृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्त्वा तान्तः परमशिव वामाक्षि परवान् तिथिर्षुः कामाक्षि कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विसुष्यन्तां प्रज्ञा सरितदुदितग्रीष्मसमया प्रभावेण क्षीणे सति मम मनः केकि के निशुचा त्वदीयः कामाक्षि स्फुरितचरणाम्बोधमहिमां नगपतिसुते किं न कुरते ीण्राणं चेतो भवनवलभीसिम्निचरणा प्रदीपे प्राकाश्यं दधति तव निर्धूततमसी असि मा कामाक्षी स्वयमलघु दुष्कर्मलहरी विघूर्णन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति सूक्तिर्नखकिरणमुक्तामणितते मणितते रासोत्तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भवने मुनीनां ज्ञानाग्नेररणिरयमङ्घ्रिर्विजयते नमस्तैः संसेव्यः सततमपि कामाक्षि विबुधै तुतो गन्धर्वश्री सुललितविपञ्चीकलरवैः भवत्या विन्धानो भवगिरिकुलं जृम्भिततमो बलद्रोही माता शरणपुरोहतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसा घनच्छाया पूर्णं शुचिमपि नृणां स्तापशमनं न खेन्दुज्योत्स्नाभि शिशिरमपि पद्मोदयकरं न मामः कामाक्ष्या चरणमधिकाश्चर्यकरणम् कवीन्द्राणां नानाभणितं गुणचित्रे कृतवचः प्रपञ्चव्यापारप्रकटनकला कौशलनिधिः अधः कुर्वं नब्जं नमस्य कामाक्षा चरणपरमेष्टि विजयते भवत्याकामाक्षि स्फुरितपदपङ्केरुहभुवां परागाणां पूरै नामा स्मृष्टे हृदयं कुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तवत्रस्तं पादात् किसलयमरण्यान्तरमगां परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षि द्वितयमपि मुक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा यधाढ्यम् निगमवचसाम् देसिक कृपा कटाक्षार्क ज्योतिषमितममता बन्धम् तमसः यतन्ते कामाक्षि प्रतिदिवसमन्त्राद्धडयितुम् त्वदीयम् पादाब्जम् सुप्रति परिपाकेन सुजनाः जडानामप्यम्बस्मरण समये त्वश्चरणयो भ्रमन् मन्दक्ष्माद् भृद्गुम गुमिताः सिन्धु प्रसन्ना कामाक्षि विभान्ति स्वच्छन्दम् भणितयः वहन्नप्यश्रान्तम् मधुरनिनदम् हंसकमसौ तमेवाधः कर्तुम् किमिव यतते केलिगमने भवस्यैवानन्दम् विददतिकामाक्षिचरणो भवत्यास्तद्रोहम् भगवति किमेवम् वितनुते यदत्यन्तम् तां यच्चलस गतिवाप्तस्वपि शिवे तदेतत् कामाक्षि प्रकृतिर्मदुलम् ते पदयुगम् सङ्घट्टम् कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथम् मनोरङ्गे मध्ये विभुधजनसम्मोदजननी परागव्या सङ्गा सरसमृदु सञ्चार सुभगा मनोज्ञा कामाक्षी प्रकटयतुलास्य प्रकरणम् रणन्मञ्जीराते चरणयुगली नर्तन परिष्कुर्वन् मातः च विषये परा चामहृत्पद्मम् परमभणितेनाम् च मकुटम् परस्ते पादोऽयम् परिहरतु कामाक्षि महता पराधीनत्वं मे परिमुषित पादोजमहिमा प्रसूनैः सम्पर्काधमरतरणे कुन्तल भीष्टानन्दानादनिशमपि कामाक्षिणमताम् स्वसङ्गात्कङ्केलीप्रसवजनकत्वेन च तव त्रिधा दत्ते वार्ताम् सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयत् पालयति यो వినిక్షిప్తం స్వస్మిన్ మునిజన మనోరత్నమనిసం సరాగస్్యోద్రేకా సత్యామాక్షితరసే పాదోసౌ కలయరుచిం చోరయతి తే సదా స్వాదం కారీయలహరీ సాలికనికాం సమాస్వాద్య శ్రాంతం హృదయసుకపోత జనని कृपा जाले पाले क्षणमहिषिकामाक्षि रबसा गृहीत्वा रुद्धिधा चरणयुगलीपञ्जरपुटे धुनानाम् कामाक्षि स्मरण लवमात्रेण जडिमा गूढस्थितिनिगमनैकुञ्जकुहरे अलभ्यम् सर्वेषाम् कतिचन लभम् सुकृतिना चिरादन्वेष्यान्तास्तव चरणसिद्धौषधमिदम् रणन्मञ्जीराभ्याम् ललितगमनाभ्याम् सुकृतिनाम् मनोवास्तव्याख्याम् अधिततिमिराभ्याम् न करुचा निधेयाभ्याम् पत्या निजशिरसिकामाक्षि सततम् नमस्ते पादाभ्यां नळिनमृदुलाभ्यां गिरिसुते राकेन्दु प्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या समधन परिषदा मनो भृङ्गो मत्कः पदकमलयुग्मे जननिते प्रकामं कामाक्षी त्रिपुरहर वामाक्षि रमताम् शिवे संवित्पासे शशिशकलचूडप्रियतमे शनैर्गत्यागच्च जितसुरवरे भे गिरिसुते संतस्ते ते सन्तस्ते सदा बुद्धं चित्ता प्रमदकरियुधं दृढतरम् यशसूते मातार्मधुरकवितां पक्ष्मलयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रधयते सताम् पासग्रन्थिम् सिधलयति किम् कीं किम् न कुरुते प्रसन्ने कामाक्ष्यः प्रणति परिपाटी चरणयोः मनीषाम् माहेन्द्रिम् ककुभमिव का ते कामपि दशाम् प्रधत्ते कामाक्ष्या चरणतरुणादिच्च किरणः यदि ये सम्पर्के द्रुतरसमरम् दातवयताम् परीपातम् धत्ते परिमलवति सूक्तिनळिनी पुरा माराराति पुरमजयदम्बस्तव प्रसन्नायाम प्रसन्नायां सत्यां त्वयितु हि न शैलेन्द्रतनये अतस्थे कामाक्षि स्फुरतु समायाते मातर मम मनसि पादाब्जयुगळम् पदद्वन्दम् मन्दं गतिषु निवसन्तं हृदि सताम् गिरामन्ते भ्रांतं कृतकग्रहितानां वरिपृढे जनानामानन्दम् जननि जनयन्तम् प्रणमताम् त्वदीयम् कामाक्षी प्रतिदिनमहां नौमि विमलम् చరణన స్తోత్రశతకం జపే నిత్యం భక్తు నిఖిల జగదాహ్లాదజనకం సవిశ్వేషం వంద్య సకల కవికైకతిలకారా భోగా పరిణమతి చిద్రూపకళయా మన ఛానల్లో ప్రసారం అవుతున్న అన్ని భక్తి కార్యక్రమాలు మరియు ఇతర కార్యక్రమాల లింకు మీ మొబైల్ కి రావాలి అనుకుంటే డిస్క్రిప్షన్ లో ఉన్న మా వాట్సప్ గ్రూప్ లో జాయిన్ అవ్వండి అన్ని భక్తి కార్యక్రమాలు మిస్ కాకుండా వీక్షించండి ఆ భగవంతుని కృపకు కరుణకు పాత్రలు అవ్వండి మా కార్యక్రమాలను వాట్సాప్ గ్రూప్ టెలిగ్రామ్ గ్రూప్ మరియు ఫేస్బుక్ పేజీలోనూ కూడా వీక్షించవచ్చు